हरिः ॐ मा नमस्ते रुद्रमन्यगौतोदैकवे नमः। बाहुभ्यां मुदते नमः। जातिरुद्रशिवातनोरघोरा पापकाशिनी दयानसन्दा छन्दमया गिरिशन्दाभिजागशी जामिगुं गिरिशन्दहसे ध्रुवयस्तवे शिवाङ्गिरिधृता कुरुमादिगुंसि पुरुगं जगत शिवेन वचसा त्वा गिरिशा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अद्य वोचदीप्ता प्रथमो वेद्यो विगग अहिञ्ज सर्वाञ्जं वयं सर्वासजातुराण्यो दराजी परासुव असोयस्ताप्रो अरुणौ तव बृहो सुमङ्गलः देशेन गुङ्रुद्रा अभितो दुक्षिताः सहस्रशो वेगा गुङ्गेणैमहे असो यो वज्रपतिनीरग्रीवो विलोहितः उदेनं गोपा अदृष्णन्न दृष्णन्नुदार्यः सदृष्टो मृडजातिनः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मे अथो जेयस्य सद्वानो अन्तेभ्यो करं नमः प्रमुञ्चदन् वनसु वयोरात्म्योर्यम् दास्यति हस्तैकवः पराता भगवो बपाविद्यं तनोः कविर्दिनो विशल्यो मानवाम् उत अनीषण्णशयायिकव आपुरस्य निषङ्गतिः याते हेतिर्मीनुषमहति बभूवदेतनु तयास्मान् विश्वतक्रमया परिभुज परिदेदन्वनो हेतिरस्मान् वृणतो विश्वतः अथो न्यायभूरिसवारि अस्मिन्निदेहिदम् अवधक्य धनुषको सहस्रादशति भुजे विशीयशल्यानामुवा शिवो नः सुमना भव। नमस्त आयुधाय नाददाय विष्णवे उवाभ्यामुदते नमो बाहुभ्यां तव दन्वने मानो महन्तमुदमानो अर्भगं मानौक्षन्तमुदमानौक्षितं मानो मदीः पितरं होतमातरं मानः श्रियस्तन्वो रुद्ररीरिगः मानसो गेतनजि मान आयुगि मानो गोघुमानो अश्विगुरीरिगः मानो वीरा रुद्रवामिनो सदा आवामहे। ॐ भगवते साम्ब सदाशिवाय नमः। बोलिए शंकर भगवान की जय। ॐ दिव्य कुंडल हार मुज्ज्वल मस्तकोज्ज्वल लोलिता गंगकुंडल नेत्रमोज्ज्वल चंद्रशीतल भाषिता हस्त निर्मल दंड त्रिशूल बालकोमलदारिता हे शिवा पदे पार्वती पदे त्राहि मां भवसागरम्। हे शिवा पदे पार्वती पदे त्राहि मां भवसागरम्। ब्रह्मरूपिणि विष्णुमोहिनि सर्वक्षेत्रणि शोभिता देहधारिणि विष्णुवासिनि रूपकामिनि सञ्चिता देवकामिनि नागपत्निनि सर्वशिरोमणि सेविता हे शिवापति पार्वती पति त्राहि मां भवसागरम्। हे शिवापति पार्वती पते त्राहि मां भवसागरम्। वह्नि कर्पूर रूप भास्कर पादिनूपुरमर्दिता चन्द्रभास्कर कान्ति प्रभाकर कर्मकेश्वर सूचिता भूतकेचर सिंह। शार्दूल प्रेतभूषण भूषिता। हे शिवापति पार्वती पति त्राहि मां भवसागरम्। हे शिवापति पार्वती पति त्राहि मां भवसागरम्। पद्मलोचन नन्दिवाहन शेषभूषण भूषिता। भस्मलेपन चर्मधारण सृष्टिधारण रचिता। पञ्चयान काम मर्दन योग साधन साधिता। हे शिवापति पार्वती पति त्राहि मां भवसागरम्। हे शिवापति पार्वती पति त्राहि मां भवसागरम्। देव किन्नर देव गोचर भूतरातर भूषिता। आदि गोचर पार्वती वर मंत्र साधन साधिता। त्राहि मां शिव त्राहि मां शिव त्राहि मां हर भाषिता। हे शिवापति पार्वती पति त्राहि मां भवसागरम्। हे शिवापति पार्वती पति त्राहि मां भवसागरम्। बोलिए शंकर भगवान की जय। हरि ओम। गणानां त्वा गणपतिं हवामहे, प्रियाणां त्वा प्रियपतिं हवामहे, निधीनां त्वा निधिपतिं हवामहे। वसोममयामजानिर्वदमातुमयासि गायत्री त्रिषु जगत्यानुषुपञ्चासः बृहद्श्रिया त्रिपदाया चतुपदा त्रिपदाया जगत्पदाः दिशन्नाया दशचन्दाः ज्योतिभिः सम्यन्तु सह सोमाः सह छन्दसः पितः सह प्रमालिकयः सप्तदेव्याः पूर्वे मनुदृशदीरा अन्वाले दिरे रथो नरकृष्णाय जाग्रतो दूरमुदे मण्डलोपसदति वेदि दूरङ्गमं ज्योतिमं ज्योतिरेकण्ठन्मे मनः शिवसङ्गमतो येन कर्माण्यपसो मणिहिना यमे गृह्णवन्ति विदधे बुधिराः जदपूर्वं जक्षमन्तः प्रयाणान्तन्मे मनः शिवसङ्गमस्तो यत्र ज्ञानमुदचेतो ज्योतिरन्तरमिदं प्रयासो यस्मिन् हृदे किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्गमस्तो येनेदं बोधं भुवनं परिहितममितेन सर्वं येन यज्ञसायते सप्तहोता तन्मे मनः शिवसङ्गमस्तो यस्मिन् हरितः सामजो यस्मिन् प्रतिष्ठिता रतना भाविवाराः यस्मिन् चितगुं सर्वमोदं प्रयाण तन्मे मनः शिवसङ्गमस्तो सुखारतीर्वामि वयं मनुज्ञाने नीयते विषुर्वाजिनैव हतविषं जविषं तन्मे मनः शिवसङ्गमस्तो हरि ओम। सहस्रशीर्षपुरुषः सहस्राक्षः सहस्रपात् ततो मृगो सर्वस्मृत्वा तदिकदशङ्गुलं गुरुगहे वेदगो सर्वं चतुभूत यच्चाव्यं उदामेतद्वशेषाणो जगन्नेन आदिरोहति एतावान् महिमा जायास पौरुगः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्भुवने पुरुगः पादोऽसेह भवत् पुनः ततो विभुं प्रग्रामशासनानशने अभि ततो विराजयायत विराजो अधिपूर्वः स जातो भूमिमदो पुनः तस्मादेन सर्वभूतः संप्रिगं प्रिगतायं पशुस्थानगरे वायव्या तारण्या ग्राम्यासरे तस्मादज्ञा सर्वभूतरितः सामानियते छन्दागुधियगिरे तस्माद्यतु तस्मादयायत तस्मादस्वा अयायन्तये गोभया ततः गावो हरिरे तस्मात् तस्माजाता अयावयः तं जज्ञं परिविपरोक्षं पुरुगन्या। तेन देवा अययन्त सद्यारिवयसि यत्पुरुगन्ततो गदिराव्यग्रभयन्नामुखं किमस्यासीत् किं बाहो किमोरोपादाहुतीति ब्राह्मणोऽस्य मुखमासीत् बाहोरायण्यः कृतः ओरो तदसैर्देशः प्रव्याङ्गं शूद्रो हयायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राकाशप्राणसमुखादग्निरजायत नाभ्यायासीदन्तर्क्षगं चेष्णो यो समवर्धत पृथिव्यां भूमिदिशः श्रोत्रं तथा लोकान् अकल्पयन्नाय पूर्वेणाम्बिका देवाय वसन्तो ध्यासीतायां गृह्मात्मः शरदविः सप्तास्यासन्वरिदय स्त्रीः सप्तसमिदः कृताः देवाय व्यसन्तन्वानावदनं कुर्वं वयोमाजनेन देवासानि धर्माणि प्रथम न्यासन्नाते हणागम् महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्यः संवृता पृथिवेन स च विश्वकर्मणः समवर्तताग्रे तस्य दुष्टा विदधरूपमेति तन्मतस्य देवतमाजानमग्रे वेदाहमेदं पुरुगमान्दवादित्यवर्णं तमसः परस्तादो भविर्वागिमित्युमेधिनन्यः वन्दा विदधेयनाय प्रयापतिचति गर्वे अन्तरजायमानो बहुधाभिजायते तस्य योनिं परिपश्यन्ति धीरास्मिन्नतसुभुवनानि विश्वा यो देवेभ्य आदपति यो देवाना पुरोहितः पूर्वो यो देवेभ्यो जातो नमो रुचाय ब्रह्मणे रुचं ब्राह्मण जनयन्तो देवा अग्रे तद्भुवनाय सैवं ब्राह्मणो विद्यतस्य देवा असन्वसे श्रीसते लक्ष्मीरत्न्यामहोरात्रे पार्श्वे नक्षत्राणि रूपवशिणो व्यासं इदान्निगानामोह्महिगान सर्वलोकं ब्रह्मैगान हरि ओम आशोषिशानो निगमो न भीमो गणा गणः शोभर्षणगणीनाम सङ्क्रन्दनो निमिख एकवीरः शतगुं सेना अयसागमिन्द्रः सङ्क्रन्दनेन निमिगेन विष्णुना स्तवनेन विष्णुना तादिन्द्रेण जयत सहजुतो नरैगोहसेन विष्णुसैगुवते सनिकं कृपशे सयुधाइन्द्रो गणेन सकुंसिताय सोमपा बाहुर्दशरदग्रं प्रतिहिता बृहता बृहस्पते परिधीयारतेन अर्चोहामित्रानपवर्धमानः भ्रमञ्जन् सेनाः भ्रमिणो युधायुष्माकमे ध्वरितारथानां बलवीय सवीरः प्रवीरः सहस्वान्वादी सहमानौग्रः अभिवीरो अभिसत्वासहोजा जेन्द्रमिन्दरसमापिशको गोत्रविदं गोविदं वज्रबाहुञ्जयन्तमतमप्रणन्तमोजसा इमगुं सजाता अणुवीरयध्वमिन्द्रगुं सखायो अनुसगुं लभध्वं मा अभिगोत्राणि सहसा गाहमानो दयो वीरः शतमन्युरिन्द्रः दुष्टवणः वेदनागाणयुर्योरस्माकगुं सेना अवतु प्रयसो इन्द्रः सानेता बृहस्पति दक्षिणा यज्ञः पुर एतु सोमः देवसेना नाम नामभिवन्दीनाञ्जयन्तीनामरुतो यन्त्वग्रह्म इन्द्रस्य वरुणसराय अव्यानामरुतागुं जगद्ब्रह्म महामनसा भुवनशवाना गोगो देवानां जयता यन्तु गोगाः अस्माकमिन्द्रः समृतिः गोगाः अस्माकमिन्द्रः समृतिर्त्वयेव अस्माकं वीरा उदरे भवन्तस्माहुदेवा अवता अमीगो अमीघञ्जितं प्रतिलो वयन्ति गृहाणां परिः मित्रातमसा सजन्ताम। प्रजापरापदजरते ब्रह्मसगुंसिते गच्छातव्यम् स्वामी जञ्जनो जिगा वेदानयदा नर इन्द्रो वः शर्मयजतो ग्रावाः सन्नु वाहवो नाजिज्ञायता सद असो जासेन मरुतः परेकाममेतिन ओजसास्पतमाना ताङ्गोहतनमसा व्रतेन यदामि अन्यो अन्यन्नयानन्ना यत्र वान् सम्पदन्ति कुमारा विशिगा इव धन्न इन्द्रो बृहस्पतिरादिभिः शर्मजशतो विश्वाः शर्मजशतो कर्माणि ते भर्मणा साधयामि सोमस्वाराजामि तेनानुवसामा पुरोर्वरीयो अरुणसे कृणोतु जयन्तकानुदेवा मदन्तो हरिः यो मा विभ्राट्यहत्तिवतु सोम्यं मध्वायुतजज्ञापदा मा वातयोतो यो अभिरचतमायाः भवोगपुरुषाभिराजति उद्यञ्जातवेदसन्देवं वान्तिकेतवः दिशे विश्वाय सूर्यं मा येन पापकचक्षसा पुरण्यन्तञ्जना अनूतं वरुणवशसि देव्यावद्रयो आगतकुम्भतेन सूर्यत्वचा मद्राजगिरं समञ्जादेयं प्रनगदायं तेन चित्रं देवानां मातां प्रणदा पूर्वदा विश्वदेवता जेषितानिं परिगणकं स्वविदं मा प्रतीतेन वृजनं सोहसे दुणिमाशु जयन्तमनुया सुवर्तसे अयं तेन चोदयति कर्मायोर्यरायो रजसोऽभिमाने इममवागुं सङ्गमे सूरसर्जनविक्रामति वीरिहन्ति चित्रन्देवानामुदगाधनीगञ्चमित्रस्य करुणस्याग्नेः आप्राद्रावापितवि अन्तर्क्षकुं सूर्य आत्मा जगदसुवज विविधेषु षष्टि विश्वानरः सविता देव एतो अभियथा युवानो मदस्थानो विश्वं जगति पितवे मणिकं जगदजगमित्रान्नुनगा अभिसूर्या स्रवन्तदिन्द्रदेवसे धरणि दशतो ज्योतिष्कृतसि सूर्यं विश्वावासिरोजनं मातसूरस्य देवत्वं महित्वं मध्वाग्रतो विरतगुं सञ्जवाराजलेदयकारिदः सदस्तादात्वात्रिवास्तस्नुदेसि तस्मै तन्मितसवरुणस्याभिलक्षे सूर्यो रूपं कृणुते जोगतसे अशपशवानः विषमण्युदरितः संवरन्ति वन्महासि सूर्यगणादित्यमहासि महसे सुतो महिमापनस्य देवमादेव महासि वसूर्यश्रवमहासि सम्रादेव महासि नन्ना देवानां सूर्यः पुरोहितो विभुज्योतिरलाम्यं मा शायन्त इव सूर्या विश्वेन्द्रस्य वक्षत वसो निजाते जनमान ओजसा प्रतिवागन्नदीदिमा अद्यादेवा उदिता शूरस्य निरगुं असः विवृता निरव्यात तन्नो मित्रो वरुणो मामहन्तमादितेदिन्दो पृथिवी उत द्योः वा कृष्णेन रजसा वर्तमानो निवेशयन्नमृतं नित्यन्त हिरण्यजेन सलिता रथेन देवो याति भुवनानि हरिः ॐ मा नमसे रुद्रमन्यवोदोदैगवे नमः बाहुभ्यामुदते नमः जाते रुद्रशिवा तनोरघोरा भाभगाजनि अयान सन्नोषं समया गिरिशन्ताभिजागशीनामिगुं प्रवयसवे दिवाङ्गिरिधरां गुरुमाहि गुंसीः पुरुषं जगत शिवेन वचसा गिरिशा शमदामसि यथा नः सर्वविदगदयभूमणा सताद्यवोचददेवता प्रथमो देवो विहग अयेन्द्रसमानं वयस्तमाचलातुरन्योदराजीः परासमासोजसाम्रो अरुणसम्रो सुमङ्गलः जेतेन गौरुद्राहितो दिश्रिता सदृशो मेघागुंहेण धीमहे असोजो वसुपतिनी सग्रीवो विलोहितौ तेनङ्गो वा हरिहन्नरिहन्नहार्यः सदृशो प्रणयादिनः नमो सुनीलग्रीवाय सहस्राग्राय पीठुगे अतो जे सुमानो हन्तेभ्यो नमः प्रपञ्चसन्मनसमयो राज्ञो याचते अस्वैकमहापराधमगभो अभ्यन्तनो कपतिनो विशल्यो मानवामुदाहणे चक्रसजायकवः पुरसनिगङ्गदी जाते धनो दयास्मान् स्वर्गमया परिभया परिते धन्वनो ये दिरस्मान् प्रणतो विश्वतः अतो जयगुणसवारे अस्मिन् देहिदं कल्याणां भव शिवो नः सुमना भव नमसायुधायानाददाय षण्देवोभ्यामुदते नमो बाहुभ्यां तव धन्वने मानो मान्तमुदमानो अर्बलं मानभ्रन्तमुदमानो कृतं मा मानोवतीः पितरं मोदमातरं मानसो वेदनये मानायुभिमानो लोकमानो गुरीर्गामानो वीरार्द्रमामिनो मतिरभिगन्धः नमो हिरण्यवाहवे सेनानि दिशञ्च पदये नमो नमो वृषेभ्यो हरिकेशेभ्यः पशूनां पदये नमो नमः शवेन्द्राय धीमते पदीनां पदये नमो नमो हरिकेशाय हरिकेशायोपवीतिने पुषाणां पदये नमो नमो बहुषाय व्याधिनीनानां पदये नमो नमो भवसहिते जगतां पदये नमो नमो रुकाय तदायिने केन्द्राणां पदये नमः सूताय हन्ते वणानां पदये नमो नमो रोहिताय सुपदये विषाणां पदये नमो नमो भुवद्वये वाजिमृगाय पदीनां पदये नमो नमो मन्त्रिणे पाणिजाय वृषाणां पदये नमो नमो दीर्घोगाय ग्रन्थयते पदीनां पदये नमो नमः कृष्णाय दया जावते स्वानां पदये नमो नमः सहमानाय व्याधिनां पदये नमो नमो निगङ्गिणे गगुवाय सेनानां पदये नमो नमो निजेरवे परिचराय रम्याणां पदये नमो नमो वञ्चते परिवञ्चते सायूनां पदये नमो नमो निगङ्गिणै गुरिपदे स्कराणां पदये नमो नमः श्रीकालिभ्यो रिवाङ्गयोषणां पदये नमो नमो शिवभ्यो नवन्दरभ्यो विणिन्दाणां पदये नमः नमः श्रीणे गिरिजराय कुलञ्जानां पदये नमो नमो युगो धन्वानि वसवो नमो नमः आतङ्कानि प्रतिदलानि विषवो नमो नमः आजिषवो वसवो नमो नमो विषभ्यो विषवो नमो नमः सभ्यो जातिवसवो नमो नमः ज्ञानेभ्यः आसीने वसवो नमो नमः शिवो लावसवो नमो नमः सवाभ्यः सवापतिवसवो नमो नमः जयभ्यो जवतिवसवो नमो नमः अभ्यादिनीभ्यो विविधन्ति वसवो नमो नमो गणाभिगुमति वसवो नमो नमो गणेभ्यो गणपति वसवो नमो नमो भ्रातेभ्यो भ्रातपति वसवो नमो नमो कृषेभ्यो कृषपति वसवो नमो नमो निरूपेभ्यो विश्वरूपे वसवो नमो नमः सेनाभ्यः सेनानि वसवो नमो नमो रथेभ्यो रथे वसवो नमो नमः गृध्र्यासङ्गेति वसवो नमो नमो माध्यर्वगे वसवो नमः नमस्कारकाले वसवो नमो नमः कुलालेभ्यः कर्माले वसवो नमो नमो निघातेभ्यः कञ्जुले वसवो नमो नमः षड्योगिने वसवो नमो नमः शुभ्राशुपति वसवो नमो नमो भवाय चक्राय च नमः शरभाय च वशुपतये च नमो नीलग्रीवाय च जटिकण्ठाय च नमः कप्रतिने च वृतकेशाय च नमः सहस्राख्याय च यतधन्वने च नमो गिरिशयाय च विविधाय च नमो मेरुशमाय कुमते च नमो रस्ताय च वामनाय च नमो व्रते च वर्गीयसे च नमो वृथासविदे च नमो ध्याय च प्रथमाय च नमः सवेदाजिराय च नमः शीघ्राय च शिभ्याय च नमौर्म्याय च वसन्याय च नमो नादेयाय च दिव्याय च नमो देशाय च गणेशाय च नमः पूर्वजाय च परजाय च नमो मधुमाय च भगल्वाय च नमो जगन्याय च उद्याय च नमः दोभ्याय च प्रतिश्रयाय च नमो याम्याय च गेम्याय च नमः रोग्याय च वसन्याय च नमो उर्वर्याय च कल्याय च नमः भन्याय च वृक्षाय च नमः शर्वाय च प्रतिशर्वाय च नमः शोकीनाय च शरदाय च नमः शूराय च वेदिने च नमो बिल्बिने च गवजने च नमो भर्मिणे च वरोधिने च नमः सुताय च युतसेन्याय च नमो धुन्दुव्याय च अरण्याय च नमो दृशते च प्रमिषाय च नमो निगङ्गिने जयकुजिमते च नमः तीक्ष्णे गवेशाय च नमः स्वायुधाय सुतन्वने च नमः सुत्याय च वध्याय च नमः काट्याय च दीप्याय। च नमः गुल्याय च सर्स्याय च नमो नादेयाय च वेगन्त्याय च नमः गोप्याय चावन्याय च नमो मेध्याय चारभ्याय च नमो मेघ्याय च विदुत्याय च नमो वर्ग्याय च वर्ग्याय य च नमो वाद्याय च रेभ्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय चन्द्राय च नमः साम्राय चारुणाय च नमः शङ्कवे च पशुपतये च नमो उग्राय च भीमाय च नमो देवताय च दुर्देवताय च नमो हन्त्रे च हणीयसे च नमो वृजेभ्यो हरिकेशेभ्यो नमः नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः वाजाय च वाजाय च नमः मदरणाय चोदरणाय च नमः कीर्त्याय च मूल्याय च नमः शस्याय न्याय च नमः शिवस्याय च प्रभाध्याय च नमः केवुञ्जलाय च हिरण्याय च नमः कपर्दनये च पुलसये च नमः हिरण्याय च प्रमध्याय च नमो भद्राय च कौस्याय च नमः तल्प्याय च गृहित्याय च नमो हृद्याय च नेव्याय च नमः काठ्याय च वरेष्याय च नमः शुक्याय च हृद्याय च नमः बाहुद्याय च हृद्याय च नमो लोप्याय च लोलप्याय च नमः उर्व्याय च सुर्व्याय च नमः वरणाय च वरणसदाय च नमः कुर्माणाय च विकृते च नमः आगितते च प्रगितते च नमः कृतोदनमो नमो नमो वः दिगेभ्यो देवानां मुनेभ्यो नमो बृहत्केभ्यो नमो विमुखेभ्यो नमः आनिरतेभ्यः तापे अन्नसमते दरिद्रनीललोहितासा प्रयाणां मेघां पशूनां निर्माणो मोचनः किञ्चन मम दायि मारुताय तपसे कपदिने वीराय प्रवरामहे मसि तथा समसदिपदे चतुपदे विमाम्बुषङ्ग्रामे अस्मिन्ननादुरन्मा जातयर्दृशिवासनो शिवा विशुभः वेगरे शिवा जीवसे परिणोर्मसे द्रुविणकुतुरे दुर्मजायोः अवशिरामकवसमेण सोमाय तनयाय मृणामेरुणमशिव तव शिवो नः सुमनामवामरणे वृषायुरङ्गाय कृतिं वसानमाचरमिनागं विवृतागही विगिरगलिलोहितनमसे सुमगाः दासे सहस्रगुहे तयोन्यमस्मन्यमण्डलानि दासयो बाहो सवेदयः तासाहि पराजीनामुखाकृतिय संज्ञादा विजयभूतानामधिपतयो विजातागपदिनः देगागुंसयोजने ये पदापरिरक्षेण जे तीर्थानि गङ्गेः देगागुंसयोजने जे नेकविविधन्ति पात्रे गोविदोजनानां देगागुंसयोजने वाणि जायेतावर्तस्य भूयागुंसोऽग्नाभिदत्रे देगागुंसयोजने तन्मसि नमो सुरेभ्यो ये दिव्ये कामरगमिगवादेभ्यो दशप्राजे दशदक्षिणां दशपचेभ्यो स्वाहा तेभ्यो नमो सुतेनो बन्धुतेनो मृणयन्दतेयं दिग्मो यशनो देणितमेकायं मे नमो सुरेभ्यो ये ये कामादैगवादेभ्यो दशप्राचे दशदक्षिणां दशपचेभ्यो दशो देभ्यो नमो सुतेनो बन्धुतेनो मृणयन्दतेयं दिग्मो यशनो देणितमेकायं मे नमो सुरेभ्यो ये पृथिव्यां ये कामन्नमिगवादेभ्यो दशप्राचे दशदक्षिणां दशपचेभ्यो दशो स्वाहा देभ्यो नमो सुतेनो बन्धुतेनो मृणयन्दतेयं दिग्मो यशनो देणितमेकायं मे हरि ओम भयगुं गोमृते मनदनो गोमृदाः प्रयामन्तः सदेवै एकदेर्द्रवागः सहस्रं अवरुद्रमदीयं हलेपत्र्यम्बकं वा यथा नो वसुन्दर्याणः श्रेयस्सदानो व्यवसायत वेगयमसि वेगयं गणेशाय पुरुषाय मेघयं सुखं मेघाय मेघैरं वन्दयामहे सुगन्धिं तुषिवर्धनं मा उर्वारुकमेव वन्दनामृत्योर्मुखेयमामृताचर्यम्बकं जयामहे सुगन्धिं पतिवेदनं मा उर्वारुकमेव वन्दना द्वितीयो श्रीयमाहुतः एतते रुषावसन्तेन मरोमोजपदो देहि। प्रतिवासायैवं सन्नः शिवोधीद्रायुगं समधनेन शिवद्रायुगमाय तन्नो सुद्रायुगं शिवो नामाशिवदेविता नमसे सुमामाहि गुरुदेः निर्वदयाम्यायुगेनाध्याय प्रेरणाय आयुर्भोगाय स्वायोर्याय हरिः ओं व्रजभीमजमातचतुर्यसासाजविगिवः स्वाहा हृदयनाशममताभ्यामीशानामन्युनामहादेवमाश्मे परशतेनो देवं वनिषुणामसिरहणो शृङ्गेनि घोषाभ्याम् उग्रलोहितेन मित्रघोषो वृतेरुद्रतो वृतेन्द्रेण प्रकीर्णेन मरुतो फलेन साध्यं प्रमुदा भुवशरण्डयरुद्रयान्दावर्षते महादेव जगजवशमणिलो पशुपते पुरीतदा लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वजय स्वाहा त्वजय स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मागुसेभ्यः स्वाहा मागुसेभ्यः स्वाहा स्नाभ्यः स्वाहा स्नाभ्यः स्वाहा स्तभ्यः स्वाहा स्तभ्यः स्वाहा मद्भ्यः स्वाहा मद्भ्यः स्वाहा रेतसे स्वाहा वायवे स्वाहा यासाय स्वाहा प्रियासाय स्वाहा सन्यासाय स्वाहा विलासाय स्वाहा व्यासाय स्वाहा जय स्वाहा ज्योतिषे स्वाहा ज्योतिर्माणाय स्वाहा योगाय स्वाहा तपसे स्वाहा तपसे स्वाहा तपमानाय स्वाहा तपसाय स्वाहा धर्माय स्वाहा नित्यये स्वाहा प्राचीने स्वाहा मेघयाय स्वाहा यमाय स्वाहा सखाय स्वाहा मतवे स्वाहा ब्रह्मणे स्वाहा ब्रह्मत्याय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा देवपृथिव्याः स्वाहा हरिः ओम्। बाबाय च मे व्रतव च मे वेदसमे वृदीर्जमे दीर्जमे मृदुजमे सुरजमे लोकसमे श्रवजमे ज्योतिषमे ज्योतिषमे प्राणजमे बाणजमे व्यानजमे रुजमे जितञ्जमादिजमे वाक्जमे मणजमे चक्षुजमे श्रोत्रजमे दशजमे वदजमे मेनप्रपञ्च ओजसमे सहजम आत्माजमे तनुजमे शर्मजमे वर्गजमे गाणिजमे श्रीणजमे वरुणजमे शरीराणि नम आयुषमे राजमे तेन प्रपञ्च एतञ्जम आधिपत्यजमे मन्युजमे वामजमे पचमे पचमे धीमाज महिमाजमे परिमाजमे प्रतिमाजमे प्रतिमाजमे दादिमाजमे प्रधञ्जमे वृद्धिजमे तेन राजमे धनदाजमे सत्यञ्चमे हृताचमे जगञ्चमे धनचमे विश्वञ्चमे महाचमे क्रीडाचमे मोदचमे जातञ्चमे गणिकमानञ्चमे सुतञ्चमे सुखितञ्चमे तेन प्रपञ्चामानतञ्चमे वृतञ्चमे लक्ष्मञ्चमे नामञ्चमे जीवातुमे दीर्घायुपञ्चमे नवत्रञ्चमे भयञ्चमे सुखञ्चमे जयनञ्चमे सुखाचमे सुदिनञ्चमे तेन प्रपञ्चामा यन्ताचमे दर्दाचमे क्षेमचमे ऋतिचमे विश्वञ्चमे महचमे संविचमे ज्ञातञ्चमे शोचमे शोचमे धीरञ्चमे लयचमे तेन प्रपञ्चामा शञ्चमे मयचमे प्रियञ्चमे नुकामचमे कामचमे सोमनचमे भगचमे द्रविण भद्रञ्चमे श्रेयचमे वसीयचमे रथचमे तेन प्रपञ्चामा ऊर्जमे सुनिताचमे मयचमे रसचमे ऋतञ्चमे मधुचमे सृजमे सवीरचमे वृषिचमे वृषिचमे जेत्रञ्चमे ओद्यञ्चमे तेन रयसमे रायचमे मुषञ्चमे मुषिचमे विभुचमे प्रभुचमे पूर्णञ्चमे पूर्णधरञ्चमे गुयवञ्चमे कृतञ्चमे नञ्चमे सुजमे तेन प्रपञ्चामा विदञ्चमे वेद्यञ्चमे भूतञ्चमे भूषञ्चमे सुगन्धमे रतञ्चमे रतञ्चमे निर्भजमे कृतिचमे कृतिचमे मतिचमे सुमतिचमे तेन प्रपञ्चामा मयजमे नवाजमे मागाजमे धिराजमे सुखाचमे कल्वाचमे प्रियङ्गवचमे नवचमे श्यामागाचमे नीवाराजमे गौतमाचमे मयूराजमे तेन प्रपञ्चामा समाजमे मृतिराजमे वेदमे प्रमदाजमे सुखदाजमे वनस्पतिजमे हिरण्यञ्जमे चमे श्यामञ्चमे नववञ्चमे श्रीसञ्चमे प्रभुचमे तेन प्रपञ्चामा गणेशमहाभुजमे वेदुजमे ओकलेशमे गणपस्याचमे गणपस्याचमे ग्राम्याचमे बसवारण्यञ्चमे विदञ्चमे विधिजमे भूतञ्चमे बोधिजमे तेन प्रपञ्चामा वसुचमे वसितचमे धर्मचमे शक्तिचमे अर्थचमे हेमाचमे इत्याचमे गतिचमे तेन प्रपञ्चा अग्निचमे इन्द्रचमे सोमचमे इन्द्रचमे सविताचमे इन्द्रचमे सरस्वतीचमे इन्द्रचमे भूगाचमे इन्द्रचमे बृहस्पतिचमे इन्द्रचमे तेन प्रपञ्चामा रजमे रजमे वरुणजमे रजमे दादाचमे इन्द्रचमे द्वषाचमे इन्द्रचमे मरुदचमे इन्द्रचमे विवेचमे देवाय इन्द्रचमे तेन प्रपञ्चा ऋतवीचमे इन्द्रचमे अन्तचमे इन्द्रचमे दौचमे इन्द्रचमे समाचमे इन्द्रचमे नक्षत्राणिचमे इन्द्रचमे सुसञ्चमे इन्द्रचमे तेन प्रपञ्चामा अगुंसुचमे रश्मिचमे दाम्यमे तिपतिशम वागुंसुचमे निरयामचमे इन्द्रमावायवचमे मेत्रारुणचमारुणचमे प्रतिवसानचमे शुक्रञ्चमे मन्दीचमे तेन प्रपञ्चामा आघ्राणचमे विश्वदेवचमे ध्रुवचमे विश्वानरचमे इन्द्राग्निचमे विश्वदेवचमे मरुतीयाचमे निशकेवल्यचमे सारस्यमे सारस्वतीचमे आदिवश्चमे आर्योजनचमे तेन प्रपञ्चामा सुरचमे जमसाचमे वायव्यानिचमे द्रोणकर्षचमे ब्राह्मणाचमे दिगमने महाग्निचमे वेदचमे बृहदचमे बृहदचमे सुखाकारचमे तेन प्रपञ्चामा अग्निचमे धर्मचमे अर्कचमे सूरचमे। प्राणतमे सुनेव च मे पृथिवी च मे दिति च मे दिति च मे देव च मे मलयः ज्योतिष च मे यज्ञेन कल्पन्तामा भरतव च मे रथ च मे तमस मे सम्पद च मे होरात्रे उग्रे धनन्दरे च मे यज्ञेन कल्पन्तामा एका च मे द्वि च मे त्रि च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च मे एकादश च मे एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च मे एकविंशति च मे एकविंशति च मे त्रयोविंशति च मे त्रयोविंशति च मे पञ्चविंशति च मे पञ्चविंशति च मे सप्तविंशति च मे सप्तविंशति च मे नवविंशति च मे नवविंशति च मे एकत्रिंशति च मे एकत्रिंशति च मे त्रयोत्रिंशति च मे यज्ञेन कल्पन्ता चतुर्दश च मे अष्टौ च च मे अष्टौ च मे द्वादश मे द्वादश च मे षोडश च मे षोडश च मे विंशति च मे विंशति च मे चतुर्विंशति च मे चतुर्विंशति च मे षड्विंशति च मे षड्विंशति च मे द्वात्रिंशति च मे द्वात्रिंशति षट्त्रिंशति च मे षट्त्रिंशति च मे चत्वारिंशति च मे चत्वारिंशति च मे चतुश्चत्वारिंशति च मे चतुश्चत्वारिंशति च मे षट्चत्वारिंशति च मे तेन कल्पन्तामा द्रवि च मे द्रवि च मे द्रवाणि च मे द्रयोरि च मे पञ्चावि च मे पञ्चावि च मे दिवस च मे दिवसा च मे द्रवाणि च मे द्रयोरि च मे तेन कल्पन्तामा वटवा च मे वटोहि च मौजा च मे वजा च मलिनव च मे वेग च मे रणवा च मे धेनु च मे तेन कल्पन्तामा वाजाय स्वाहा प्रसवाय स्वाहा बीजाय स्वाहा कृतवे स्वाहा वसवे स्वाहा नर्मदये स्वाहा मुक्ताय मुक्ताय वेणसिनाय स्वाहा विनगोजनान्यायनाय स्वाहा न्याय मौनाय स्वाहा भुवनस्पतये स्वाहा अधिपतये स्वाहा प्रजापतये स्वाहा यन्ते रामराजि यन्तासि जमनभूते त्वापृणाय त्वाप्रजानाधिपत्याय आयुर्यज्ञेन कल्पतां प्राणोयज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां पुंसोत्रयज्ञेन कल्पतां वाग्यज्ञेन कल्पतां मनोयज्ञेन कल्पतां आत्मायज्ञेन कल्पतां ब्रह्मयज्ञेन कल्पतां ज्योतिर्यज्ञेन कल्पतां कोशयज्ञेन कल्पतां कृष्णयज्ञेन कल्पतां जगयज्ञेन कल्पतां मा प्रजापतये प्रजा अभूभेड स्वाहा हरिः ओं मारिजं वाजं प्रपदे मनोजजो प्रपदे सामप्राणं प्रपदे चक्षुः श्रोत्रं प्रपदे वागोजः सहोजो वै प्राणापानो यन्मे चित्रं चक्षुषो यते मनसो दारिद्र्यं बृहस्पति मे ददातु षण्णो भुवनस्य पतिः भूर्भुवः स्वहा कया नशिता आववदोति सदा वृतः सखा कया सचया सत्यो मदानामगुणितो वसुः कया सोतरुभ्याभराजेन्द्रो षण्णो सुधिपदे षण्णो मित्रः षं वरुणः षण्णो भवदय नमः षण्ण इन्द्रो बृहस्पतिः षण्णो विष्णुरुक्रमः षण्णो भवतागुं षण्ण सुमतो सूजः षण्णः कणिकदेवावर्जन्नो अविवयतु महानिशन्तमन्तु नः षण्ण इन्द्रावरुण राधाव्यः षण्ण इन्द्राभूकनामातोषमयाय देवी रविषयाः भवन्तु मेदये सञ्जो रविस्रवन्तु नः सोनामृतवीनो वारिजरादिमे यथा नः धर्मप्रदा आपोहितामयो वसानौ चेदनातना महिरणाय रक्षते लोभः शिवतमो रसतम नावशतीरपमादरः तस्मादरङ्गमाभवोजिन्वत आपो जनयता जनः शान्तिरन्तरिक्षगो शान्तिः वनस्पतयः शान्तिरश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेति सर्वाणि भूतानि सर्वाणि भूतानि समिषे मित्रसा समीयामहे दिते त्रिगोमायोते सन्तृषे दिव्या संयोते सन्तृषे दिव्या सम्मा नमसे हरसे शोचके नमसे वेदयः बाहुः सर्वभवो शिवो भवः नमसे सुविदिते नमसे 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 भगवन्नयतः स्वाहा समीहसे यतो यतः समीहसे ततो नो अवयं गुरो जन्नः गुरुभयाभ्यो भयन्नः पशुभ्यः श्रियाण आपो गदयः सन्तु दुष्मात् तस्मै सन्तु जोष्मात् देष्टि च भयं दिक्मः तस्य कृते वेदं पुरसाच चक्रपचरयवचेम शरदा शतं दीवेम शरदा शतकं शृणुयाम शरदा शतप्रवदाम शारदा शतमदीना श्याम शरदा शताम्बुजस्य शरदः शतात् हरि ओम् स्वस्ति नो इन्द्रो दशवाः। स्वसिनः मोगा विश्ववेदाः हरिषणे मे स्वसिनो बृहस्पतिर्ददातु मया पृथिव्यां मयो गदिशो मयो दिव्यं तारिणे पयोदा पयस्वती प्रदृशः सन्तु मयम् विष्णोरराटमसि विष्णोः शक्रेषु विष्णोऽसूरसि विष्णोर्वोऽसि वैष्णवमसि विष्णर्वे त्वा अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता दिव्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता। ॐ सद्यो जातां प्रपद्यामि सद्यो जाताय मे नमो नमः। भवे भवे नाति भवे भवस्वां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः बलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो अघोरेभ्यो घोर घोरतरेभ्यः सर्वेभ्यः सर्व सर्वेभ्यो नमस्ते रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशाना सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो। ॐ शिवो नाम पिता नमसे सोमाहि निर्वर्तयाम्यायुखे नाद्याय प्रयाणाय नायुतोगाय प्रजाय वीर्याय विश्वानि देव सवितुरितानि परासु यद्भद्रं धन्य आसु। ॐ द्यौः शान्तिरन्तर्जगं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ॐ सर्वे कामेकवेदानां सुदसो युतां सर्वे कामवेदानां गुणसेनाभिवसिञ्चति। ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु। ॐ यदक्षरं पदं भ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। ॐ अनेन कृतेन श्रीरुद्राभिषेकर्मणा श्रीभवानी शङ्कर महारुद्र प्रियङ्का नमः सदाशिवार्पणमस्तु। सत्यासन्तो यजमानस्य कामः। बोलिए शंकर भगवान की जय। हरिः ॐ वामणो ज्योतिर्युखतमायस्य बृहस्पतिर्यमिमं तनो द्वारिकं तजगुं समिमं ददातु विश्वे देवा स यो मादयन्त।